नमस्कारः दर्शकाः। वार्तावली कार्यक्रमे अद्य विशेष संवादार्थम् अस्माभिः सह अतिथित्वेन उपस्थिता अस्ति अस्मान् उपकर्तुम् उपस्थिता अस्ति प्रोफेसर डॉक्टर शशिप्रभा कुमारवर्या। नमस्कारः महोदये। नमस्कारः। वार्तावली कार्यक्रमे भवत्याः हार्दिकम् अभिनन्दनमस्तु। वेदानां विषये भवत्याः विचारान् ज्ञातुमिच्छामि। परमात्मना सृष्टेः आदौ अग्नि वायु आदित्य अंगिरसां ऋषीणाम् अंतःकरणेषु वेदज्ञानं प्रकाशितम् इत्यस्माकं परम्परा कथयति। तदनु गुरुशिष्य परम्परया एषा श्रुतिपरम्परा प्रसृता। तद् बहुकालानन्तरं ग्रन्थरूपेण ते प्रकाशिताः इत्येवं वयं वर्णनं लभामहे। अस्तु महोदय, तर्हि नित्येषु वेदेषु देशस्य विश्वस्य च समुन्नत्यर्थम् ऐक्यस्थापनार्थं तत्र नूनमेव सन्देशाः सन्ति। तेषु सन्देशेषु विषये किञ्चित्। महर्षिणा मनुना उक्तं सर्वज्ञानमयो हि सः भूतं भव्यं भविष्यच्च सर्वं वेदात् प्रसिद्ध्यति। वेदेन अस्माकं परम्परायाः, अस्माकं ज्ञानस्य, अस्माकं संस्कृतेः, अस्माकं दर्शनस्य च उद्गमः मन्यते। इदानीमेव कतिपयवर्ष पूर्वमेव यूनेस्को संस्थया ऋग्वेदः प्राचीनतमः मानवतायाः ग्रन्थः इति स्वीकृतम्। the earliest available literary document of humankind इति कथनेन तत्र अंकितमस्ति यद् ऋग्वेदः प्राचीनतमः ग्रन्थः। न केवलं भाषादृशा प्राचीनतमः अपि तु कथ्यदिशा अपि प्राचीनतमः, यतोहि अत्र कश्चन भेदः वर्गः अथवा न उल्लेखितः। समग्रस्य विश्वस्य मानवेभ्यः उदात्तसन्देशाः तत्र विहिताः सन्ति। तत्र अथर्ववेदे एकं सूक्तमस्ति, पृथिवीसूक्तं। पृथिवीसूक्तं तत्र नाम्ना तु पृथिवी वयं जानीमः यत् पृथिवी इति धरा नाम, परं प्रथनात् पृथिवी, इयं पृथिवी कदा भूमि भवति, प्रथनात् पृथिवी भवति, भवन्ति भूतानि अस्यां यदा तदा इयं भूमिः कथ्यते। तो भूमिः, पृथिवी, धरा, वसुन्धरा, हिरण्यानि, हिरण्यवक्षा, बहूनि विशेषणानि तत्र प्रयुक्तानि। परं सर्वप्रमुखम् उल्लेख्यमस्ति यत् पृथिवी इति पदेन समग्रस्य ब्रह्माण्डस्य तत्र अङ्कनं जातम्। अपि च मानवप्रकृत्योः मध्ये अद्यत्वे या विसङ्गति यद्वैषम्यं दृश्यते तद् वैदिकचिन्तने नासीत्। वैदिककाले, वैदिकसंस्कृतौ, वैदिकचिन्तने वा मनुष्याः प्रकृत्या सह अन्तरङ्गसम्बन्धेन सम्बद्धाः आसन्। माता भूमिः पुत्रोऽहं पृथिव्याः, भूमिः मम माता, अहं च पृथिव्याः पुत्रः अस्मि। यथा माता पुत्रयोः मध्ये सम्बन्धः भवति आत्मीयतायाः, तथैव वयम् अस्यै पृथिव्यै नमनं कुर्मः, अस्यै त्यागं कुर्मः, अस्याः संरक्षणं कुर्मः इत्येते सर्वे भावाः तत्र सन्नद्धाः सन्ति। सत्यं महोदये, सर्वकालेषु आचरणीयेषु वेदेषु तत्र विश्वस्य कल्याणाय कं मन्त्रं भवति स्वीकरोति अनुपालयितुं जनान् प्रेरयिष्यति? बहु सुन्दरं। वेदेषु सर्वत्रैव जनकल्याणस्य, विश्वकल्याणस्य वा भावना अस्ति। विश्वानि देव सवितर्दुरितानि परासुव। सर्वत्रैव सामूहिक्यः प्रार्थनाः दरीदृश्यन्ते। विश्वशान्तेः, विश्वबन्धुतायाः प्रथमः सन्देशः वेदेषु एव लभ्यते। मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे, मित्रस्य चक्षुषा समीक्षामहे। अपि च प्रसिद्धः शान्तिपाठः, सर्वत्र शान्तेः साम्राज्यम् अस्ति, परं मनुष्यस्य चेतसि शान्तिर्न वर्तते। अतएव प्रार्थ्यते सा मा शान्तिरेधि। सा शान्तिः या ब्रह्माण्डे वर्तते, सा शान्ति मम पिण्डेऽपि समायातु इति। सत्यं महोदये, तर्हि एतेषां वेदानां तत्र वैश्विकी प्रासंगिकता अस्ति। अत्र नारीणां कृते अपि विषयः तत्र किमपि लिखितः अस्ति? नारीणां तत्र अतीव गरिमामयं स्थानं वर्णितम्।
अद्यत्वे यत्किञ्चित् वयं पश्यामः यत् संविधानेन अस्माकं भारतराष्ट्रस्य संविधानेन स्त्रीपुरुषयोः समानाधिकारः प्रदत्तः। एष समानाधिकारः वेदस्य परिकल्पनायां सूत्रितमासीत्। वेदेषु नारी पुरुष नरश्च स्त्री पुरुषश्च अर्धांशरूपेण स्वीकृतौ। तस्माद् अर्धं वृगलम् इव स्वः। यथा तत्र दालस्य अथवा अन्नस्य द्विदलानि भवन्ति तथैव स्त्री पुरुषश्च स एकाकी आसीत्। स एकाकी नरे परं मिलित्वा तौ अस्य सृष्टेः सञ्चालनं कुर्वन्ति। सृष्टेः प्रजननं पालनं सञ्चालनं संरक्षणं च उभाभ्यामेव भवतीति स्त्रीपुरुषौ अस्य जगतः पालकौ स्तः अस्य सञ्चालकौ स्तः। एतदेव ज्ञानं वेदेषु सन्निहितमस्ति। अस्तु अस्तु महोदये, तर्हि वेदेषु येऽपि सन्देशाः सन्ति तेषां सन्देशानाम् अनुपालनपुरस्सरं राष्ट्रस्य यूनां विकासः कथं सम्भवति साम्प्रतं, यतो हि भारतस्य प्रतिष्ठा संस्कृतेनैव अस्ति, वेदाः संस्कृतेनैव लिखिताः सन्ति, तर्हि युवानः साम्प्रतिकः समाजः अपि वेदान् प्रति गच्छेत्। तदर्थं भवत्याः कः सन्देशः? अहं चिन्तयामि यदि सर्वे जनाः वेदस्य अंशमात्रमपि जानीयुः पठेयुश्च तर्हि अस्माकं समाजस्य महान् उद्धारः भविष्यति। कथं तत् सम्भवति? विना संस्कृतज्ञानेन न सम्भवति। यथा भवत्या अपि उक्तं, तर्हि संस्कृतस्य ज्ञानं वेद अध्ययनार्थम् आवश्यकं। संस्कृतज्ञानं विना वयं वेदान् अधीतुं न शक्नुमः। अत एव प्रथमं संस्कृतं पठ। यद् संस्कृतं पठनीयमेव। संस्कृतं पठित्वा वेदाः ज्ञातव्याः, वेदाः पठितव्याः। वेदाः यदा वयं वेदान् पठामः तदा वयं मानवतायाः आदिमूल आदेशान् परमात्मनः आदेशान् जानीमः। तेषां परिपालनेन जीवनस्य उत्थानार्थम् उद्यानं ते पुरुषनावयानम्। उद्यानमेव तत्र सन्निहितमस्ति, सन्दिष्टमस्ति। सर्वत्र शतहस्तसमाहर सहस्रहस्तसङ्किर एतादृशाः उदात्तसन्देशाः तत्र बहुशः समाविष्टाः। तत्र बालकेभ्यः यथा मया उक्तम्, उद्यानं ते पुरुषनावयानम्। अहमिन्द्रो न पराजिज्ञ। अहमस्मि इन्द्रः। इन्द्रः आत्मा। इन्द्रः इन्द्रियाणां स्वामी। अहमिन्द्रो न पराजिज्ञे। अहं कदापि पराजितो न भविष्यामि। अहम् आत्मविश्वासेन पूर्णः जनः अस्मि। अहं वेदस्य अनुयायी अस्मि। वेदस्य प्रचारं करोमि। वेदज्ञानस्य संसारस्य कल्याणाय अहं तत्र व्रतं धारयामि। एतादृशाः सन्देशाः बालकेभ्यः दातव्याः। सत्यं महोदये, सनातनसंस्कृतेः मूलग्रन्थेषु वेदेषु एतादृशैः आदर्शविचारैः तत्र जनाः बालाः वृद्धाः युवानः वा सर्वे एव सम्प्रेरिताः भवेयुः। एषा एव अस्मदीया तत्र कामना। वेदास्तु अनन्ताः, अनन्ता वै वेदाः। तत्र उक्तं स्त्रीविषये यथा भवतीभिः पृष्टं, स्त्रीः ब्रह्मा बभूवित। एषा वेदस्य उक्तिः। स्त्री सर्जिका भवति। सर्जिका ब्रह्मा एव। ब्रह्मा बृङ्गणात्। सर्जिका स्त्री जननी भवति। न केवलं जननी, माता अपि अस्ति। जननी जननात् परं माता माननात्। या माननीया भवति सा एव माता भवति। जननी, माता, अम्बा, अम्बालिका, धात्री इत्यादिभिः विशेषणैः विशिष्टा स्त्री तत्र वेदेषु महत्पदं धारयति। तस्याः सम्मानेन, तस्याः गौरवेण अस्माकं समाजः सर्वथा सम्भूय समुत्थानं करोतु इत्येव कामयमाना अहं विरमामि। धन्यवादाः। नमस्कारः। नमस्कारः महोदये। वार्तावली कार्यक्रमाय भवत्या समयः प्रदत्तः। भवती भूरिशः धन्यवादाः। शोभनः संवादः एषः। अधुना क्रमः